सर्वेभ्यो नमो नमः। मम नाम साहिल जगूड़ी अस्ति। अहम् उत्तरमध्यमा प्रथमवर्षे पठामि। मम पितुः नाम श्री संतोष जगूड़ी अस्ति। मम मातुः नाम श्रीमती वन्नादेवी अस्ति। मम विद्यालयस्य नाम श्री सरस्वती संस्कृतविद्यालय जोगत् अस्ति। मम जनपदस्य नाम उत्तरकाशी अस्ति। मम राज्यस्य नाम उत्तराखण्डः अस्ति। अहं स्वर्गीय डॉक्टर वाचस्पति मैठाणी स्मृतिमञ्चद्वारा आयोजितायां प्रतियोगितायां वाल्मीकिरामायणतः मम प्रस्तुतिः अस्ति। अहं वाल्मीकिरामायणस्य उत्तरकाण्डः पञ्चमसर्गतः 34 श्लोकतः 46 श्लोकपर्यन्तं वदामि। ॐ श्रीरामचन्द्राभ्यां नमः। ॐ कुतदास्तु ते रामं शुकेशातनयस्तदा चिक्रीडः सह भर्याभिः आप्सरो भरिवामरः ततो माल्यवतो भार्या सुन्दरे नाम सुन्दरी सा तस्यां पादयामास यदपत्यं निबोधत वज्रमुष्टिर्विरूपाक्षो दुर्मुखश्चैव राक्षसः सप्ताग्नौ यज्ञकोपश्च मतोन्मतो तथैव च अनला चाभवत्कन्या सुन्दर्या रामसुन्दरी सुमानिलोऽपि भर्यासीत् पूर्णचन्द्रनिभानना नाम्ना केतुमती रामा प्रणम्योऽपि गरीयसी सुमाली जनयामास यदपत्यं निशाचरा केतुमत्यं महाराजा तन्निबोधानपूर्वशः प्रहस्तो कम्पनश्चैव विकटाकालिकामुखः धूम्राश्चैव दण्डश्च सुपार्श्वो महाबलः सङ्घ्रान्धिप्रहस्तश्चैव भाषकर्णश्च राक्षसः राकापुष्पोत्कटाश्चैव कैकसी चाशुभस्मिता मालेषु वसुधा नाम गन्धर्वरूपशालिनी भार्यासीत् पद्मपाक्षी स्वाक्षी यक्षिवरूपमा सुमालेषु तस्यां जनयामास यत्प्रभो